तत्र तावत् तत्त्वम् असीति श्रुतेः यदभेदपरत्वं व्याचक्षते अद्वैतवादिनः तद्युक्तं वा अयुक्तं वा इति विचारः प्रस्तुतः। तत्र तावत् वाच्यार्थः अभेदः इति तैरपि वक्तुं न शक्यते। तस्मात् लक्षणाश्रियते, लक्षणया अभेदबोधः तत्त्वमसि श्रुत्या भवति इति तैः प्रतिपादितं। व्यावहारिकरीत्या अभिधा तत्र न आश्रियते तैः न किं कथम् अभिधायाः आश्रयणे ईश्वरस्य जीवस्य च अभेदः स्यात्। तत् त्वम् असि इत्युक्ते त्वम् ईश्वरः असि, जीवः ईश्वरश्च अभिन्नौ इत्यर्थः स्यात्। तत्तु तैरपि नेष्टं, तदनिष्टं तैः नेष्टं तत्, यतः विशिष्टयोः ऐक्यं तेऽपि नाङ्गीकुर्वते। सत्यं, विशिष्टेषु विशेषणांशत्यागेन विशेष्ययोरेव ऐक्यम् इति तेषां सिद्धान्तः। जीवः इति विशिष्टः, दुःखादिविशिष्टः जीवे इत्युच्यते, सर्वज्ञत्वादिविशिष्टः ईश्वर इत्युच्यते। तत्र सार्वज्ञम् अपि मिथ्या, जीवे यद् दुःखादिकम् अज्ञानादिकं च दृश्यते तदपि मिथ्या इति विशेषणांशत्यागेन यद् विशेष्यमात्रम् अवशिष्यते तस्य अंश एव ऐक्यं तैरुच्यते। तस्मात् विशिष्टयोः ऐक्य प्रतिपादकवाक्यम् अनिष्टं। सत्यं, विशिष्टयोः ऐक्यप्रतिपादकं वाक्यं विशेष्यमात्रपर्यवसायी यथा स्यात् तदर्थं लक्षणादिः आश्रियते। अत एव तस्य जहदजहल्लक्षणा इति नाम। विशेषणं जहति, विशेष्यम् अजहति लक्षणायम्। विशेषणं तत्र भेदः, तत् अहं विशेषणं तत्र यो जीवे दृश्यमानः भगवति ईश्वरे अदृश्यमानश्च यो धर्मः, दुःखित्वादिः अल्पज्ञत्वादिश्च, स तु त्वं पदार्थे प्रतीयमानः धर्मः, सः जीवे विशेषणं। यः सर्वज्ञः सर्वविद्यस्य ज्ञानमयं तपः जगत्कर्ता सर्वज्ञः इति यः श्रुतौ श्रूयते, तस्मिन् ईश्वरे यत् सर्वज्ञत्वादिकं दृश्यते श्रूयते तद्विशेषणं तत्र ईश्वरे। तत्र तद्विशेषणमपि मिथ्या, जीवे एतद्विशेषणमपि मिथ्या यथा स्यात् तदर्थं विशेषणत्यागेन लक्षणा करणीया भवेत्। विशेष्यमात्रस्य ऐक्यं यथा स्यात् तत्र तेषां सः सिद्धान्त इति हेतोः तदर्थं विशेषणत्यागः क्रियते। वाच्यार्थस्य यथावत् बोधे विशेषणस्यापि ऐक्यं प्रतीयते, विशेषणविशिष्टस्य ऐक्यं प्रतीयते, तत् त्वमिति। कथम् इदं न जहलक्षण इति मात्रं? जहल्लक्षणा इत्युक्ते चेत् विशिष्टमपि जह्यते। तदिष्टं नैव, अत्र विशिष्टं न जह्यते, विशेषणमात्रं किल जह्यते। विशिष्टमपि जह्यते, किम् अवशिष्यते तदानीं? चैतन्यमात्रम् अवशिष्यते। यद् विशेषणं यदा विशेषणं त्यज्यते तदा यत् स्वरूपमात्रम् अवशिष्यते विशेष्यम्। अस्तु, जहलक्षणविषये यदि उभयं त्यज्यते किम् अवशिष्यते, कः अर्थः? न सत्यं, गङ्गायां कोशः इति जहल्लक्षणा, तत्र अर्थः अवशिष्यते। नैव, गङ्गा इत्यर्थः त्यज्यते एव, तीरम् इत्यर्थः स्वीक्रियते। सत्यम्, अर्थः मम आशयः ज्ञातः, यत् भवतः प्रश्नस्य आशयः अवगतः। तीरं गङ्गायाः तीरमित्येव अवबोधो जायते, न तु यत्किञ्चित् तीरं, न तु समुद्रस्य तीरमिति इति। तत्सत्यं, परन्तु गङ्गाशब्दस्य यो अर्थः जलरयः इति, जलरयः जलौघः इति। गङ्गाशब्दस्य यो जलौघ इत्यर्थः स तु सामस्त्येन त्यज्यते इति सर्वसिद्धान्तितं। सत्यं, तस्मात् सा जहल। अत्र तु विशेष्यं न त्यज्यते, केवलं विशेषणं त्यज्यते इति। तत्र तु गङ्गाशब्दस्य गङ्गात्वविशिष्टं जलम् अर्थः, गङ्गाशब्दस्य गङ्गात्वविशिष्टं जलम् अर्थः। तत्र गङ्गात्वमपि त्यज्यते, जलमित्यर्थो विशेष्यञ्च त्यज्यते, विशेषणांशोऽपि त्यज्यते, तीरम् इति अर्थान्तरमेव स्वीक्रियते इति सा जहल्लक्षणा इत्युच्यते। अजहल्लक्षणा तु तत्र
किम् अवशिष्यते तत्र? तत्र विशेषणमप्यवशिष्यते, विशेष्यञ्च अवशिष्यते, अन्यच्च स्वीक्रियते। काकेभ्यो दधिरक्षितामिति मया दृष्टान्तः उक्तः किल, तत्र काकाः अपि विवक्षिताः, न केवलं काकाः, ये अन्ये दधि घातकाः ते सर्वेपि काकुलक्ष्यपदेन लक्ष्यन्ते इति वाच्यार्थम् अजहति, अर्थान्तरञ्च स्वीकरोति इति अजः लक्षणः भवति। अत्र तु वाच्यार्थस्य अंशतः त्यागः अंशतः स्वीकारः इति इयं जहदजहत् लक्षणा, जहदजहती लक्षणा इत्युच्यते इति तेषाम् आशयः। वस्तुतः अन्यत्र मीमांसकानां नैव, वेदान्तिनां नैव, साहित्यकानां नैव जहदजहल् लक्षणा इति वृत्तिरेव नास्ति। स्वतन्त्रतः केवलम् अद्वैतिनामेव इयं प्रक्रिया। यदि कैश्चित् अन्यशास्त्रकारैः आश्रियते अद्वैत अनुसारेणैव, अद्वैतप्रभावेन, न तु स्वतन्त्रतया। अद्वैतिभिः सत्यं येषाम् अन्यशास्त्रग्रन्थकर्तॄणाम् अद्वैते भरः, तैरपि जहदजहल्लक्षणा स्वीकृता भवेत्। स्वतन्त्रतया अन्यशास्त्रेषु जहदजहल्लक्षणा नाङ्गीक्रियते। एवं तस्मात् लक्षणाश्रयणेन इयं श्रुतिः अभेदप्रतिपादिनी इति तावत् प्रत्यपादि। इदानीम् उच्यते लक्षणाश्रयणं कदा क्रियते? लक्षणाश्रयणस्य इदं निमित्तं यत्र मुख्यार्थः बाधितो भवति। यदि मुख्यार्थ एव अबाधितः सम्भवति तदा लक्षणान् आश्रयणीया इति नियमः। तस्मात् मुख्यार्थबाधे सत्येव लक्षणा इति यदि सर्वैः अङ्गीक्रियते तर्हि तत्त्वमसि इति श्रुतेः लक्षणाश्रयणे आदौ मुख्यार्थबाधः अपेक्षितः, न चेत् लक्षणाश्रयणमेव अनुपपन्नं भवति। तर्हि कोऽत्र मुख्यार्थबाधः उच्यताम्? मुख्यार्थ एव यदि सम्भवति तर्हि अमुख्यार्थ आश्रयणमेव अनुपपन्नं भवति। तस्मात् इदानीं मुख्यार्थः भेदपरतया मुख्येव अर्थः सम्भवति मुख्ये अर्थे, किमर्थं लक्षणया अभेदपरत्वप्रतिपादनम् इति ते इदानीं पृच्छ्यन्ते अद्वैतिनः। कथं मुख्यार्थसम्भवः? एवं वर्तते किल, स आत्मा ऐतदात्म्यम् इदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति श्रुत्यानुपूर्वी। आदितः एवमति, स य एषो अणिमा ऐतदात्म्यम् इदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति। तत्र पूर्वं तावत् स य एषः अणिमा इति अणोः अणीयान् इति अणुत्वेन, अत्यन्त अणुत्वेन भगवत्स्वरूपम्, अणुतमत्वेन भगवत्स्वरूपं प्रस्तुतम्। यत् चक्षुषा न दृश्यते अणोरनुतरं यत् अणोरप्यन्तर्वर्तते नियामकतया, स य एषः अणिमा। ऐतदात्म्यम् इदं सर्वम्, एवं भगवत्स्वरूपम् अणोरनुतरम् इदं सर्वं नाम परिदृश्यमानं सर्वं जगत् तेन सृष्टं। यतः ऐतदात्म्यम्, एतदात्मनः इदम् ऐतदात्म्यं सम्बन्धार्थे ऐतदात्म्यम् इति रूपं स्यात्। तेन इदं सर्वं यः एषः अणिमा, अणोरणीयान् आत्मा जगन्नियामकः श्रुतः, एतदात्मसम्बन्धि, तत्सृष्टत्वात्, तदधीनत्वात्, तेन नियन्त्रितत्वात्, तदन्तर्यामिकत्वात् इदं सर्वम् ऐतदात्म्यम्, एतदात्मसम्बन्धिकम् आसीत्। तत्सत्यं यत् नैव ऐतदात्म्यं न, ऐतदात्म्यमपि सत्यं स्यात्। तत्सत्यं यत् ऐतदात्म्यम् अस्ति जगतः भगवत्सम्बन्धित्वं तत्सत्यं। तथा सः आत्मा, कः आत्मा इत्युच्यते? सः, एतत् आत्मसम्बन्धी इत्युक्तं। कः आत्मा? सः आत्मा, यः अणिमा इति पूर्वं वस्तुतः सः एतत् नियामकः आत्मा इत्युच्यते। इदं सत्यभूतं जगत् तदात्मनियतम् इत्युच्यते। तथा ततः परं तत् त्वम् असि श्वेतकेतो, त्वमपि सः आत्मा नासि, किन्तु तत् असि, सः असि इति न उक्तं, सत्त्वमसि इति न उक्तं। पूर्वं परमात्मा पुल्लिङ्गेन प्रस्तुतः, सः आत्मा इति। सः आत्मा सत्त्वमसि श्वेतकेतो इति वक्तव्यं स्यात्। यदि सः परमात्मैव त्वमसि इति अर्थः विवक्षितः स्यात् श्रुतेः, सत्त्वमसि श्वेतकेतो इति उक्तं, किन्तु तत् त्वमसि इत्युच्यते। तदिति पूर्वं किं प्रस्तुतम्? ऐतदात्म्यं प्रस्तुतम्, एतदात्मसम्बन्धि जगत्। तस्मात् त्वमपि तत् ऐतदात्म्यम् असि, एतदात्मना, एतेन परमात्मना नियतोऽसि, नियन्त्रितोऽसि, अधीनोऽसि इत्यर्थः स्यात्। अयं स्वरसतः मुख्यतया अर्थत्वेन प्रतिभासते। का लक्षणायाः अवकाशः, को नाम लक्षणायाः अवकाशः इति ग्रन्थकारः पृच्छति। अन्यथा नपुंसकनिर्देशः किमर्थं श्रुत्या कृतः? स आत्मा, स आत्मा सत्त्वमसि श्वेतकेतो इति वक्तव्यम्। तस्मात् स आत्मा इत्यनन्तरं पुनः तदिति नपुंसकनिर्देशेन ऐतदात्म्यम् इति पूर्वप्रस्तुतम् अत्र परामर्श्यते, न तु स आत्मा इत्युक्तः आत्मा तच्छब्देन परामर्श्यते।
अद्वैतिनं मते किमर्थं तत्र अभिधा न सङ्घटते? तदेव येषाम् अभिधा न सङ्घटते नाम यस्मात् साक्षात् बोधः साक्षात् अभेदः बुध्यते। अभेदः बोधनीयः इति तावत् तेषाम् आशयः। भेदः न बोध्यते इति तावत् पूर्वसिद्धान्तः तेषाम्। तत्र शब्दद्वयं श्रुत्वा भेदः बोध्यते, अतः अभिधा त्यक्तव्या। सत्यम्, अभिधा त्यक्तव्या। अभिधा चेत् आश्रियते, अभेदः न बोध्यते। अभेदस्तावत् अवश्यं बोधनीयः। अपि तु अस्य वाक्यस्य एषां तेषां व्याख्यानरीत्या अस्य वाक्यस्य अर्थः अभेदबोधकः एव। अतः कथम् अभिधा त्यज्यते? अस्य वाक्यस्य अभेदबोधकत्वं सत्यम् उच्यते। अभेदबोधकत्वम् अभिधया अभिधबोधकत्वं वा? एवं तत्त्वम् इति एतयोः भेदः यः दृश्यते तस्य निरासक्रियते इति। निरासक्रियताम् इति। परन्तु तेपि प्रत्यक्षविरोधात् तं नाङ्गीकुर्वन्ति। अनुभवविरोधात् सत्यं प्रत्यक्षविरोधात् श्रुतेः प्रत्यक्षबाधः भवति। यः इदानीं विशिष्टस्य ऐक्यम् उच्यते चेत् प्रत्यक्षविरोधः भवति। अहं न सर्वज्ञः, अहं न ईश्वरः इति अनुभवः जीवस्य वर्तते, प्रत्यक्षविरोधः भवति इत्येतयोः तैरपि लक्षणः श्रियते। सर्वत्र तदृशेषु विषयेषु तादात्म्यबोधकविषयेषु लक्षणः आश्रयणीयः वा? त्वं भारतीयः इति नैव, तत्र न भवति तथा। त्वं ब्राह्मणः तत्रापि लक्षणाश्रयण आवश्यकता नास्ति। त्वं भारतीयः, एकपदार्थकः ब्राह्मणः इति अन्यपदार्थकः, तत्र अभेदः बोध्यते। परन्तु यत्र विरोधः परस्परम् उभयपदार्थयोः पदद्वयप्रतिपाद्ययोः अर्थयोः यत्र परस्परं विरोधः, यत्र च विरोधे सत्यपि अभेदः बोध्यते, तत्र लक्षणा कर्तव्या। त्वं ब्राह्मणः इत्यत्र त्वम् इत्यस्य पुरोवर्ती इत्यर्थः। पुरोवर्ती इत्यत्र त्वं सिंहः इत्यत्र त्वं सिंहः, त्वम् इत्यस्य तत्र लक्षणः आश्रियते। यथा त्वम् इत्यस्य पुरोवर्तित्वम् अर्थः। पुरोवर्तिनि सिंहत्वं प्रत्यक्षविरुद्धं। यस्मात् पुरुषे एव पुरतः तिष्ठति, तस्मात् सिंह इत्यस्य सिंहसदृशे रक्षणा क्रियते। अत्र त्वं सः इत्युक्ते त्वं पुनः अभेदविषये तस्मात् भेदपरतया मुख्यार्थसम्भवेपि अमुख्यार्थम् आश्रित्यापि अभेदपरता किमर्थं श्रुतेः उच्यते इति द्वैतवादिभिः आक्षिप्यन्ते द्वैतवादिनः। अयं तावत् एकः प्रकारः प्रदर्शितः तत् इत्यस्य ऐतदात्म्यम् इत्यर्थः। त्वं तत् असि, एतदात्माधीनो असि इत्येको अर्थः परिवस्यति। अथवा एवं वा पदच्छेदः क्रियेत। सः आत्मा, आत्मशब्दवाच्यः परमात्मा स एव यः अणिमा इति पूर्वं मन्त्रे प्रस्तुतः। त्वं तु अतदसि, स आत्मा तत्त्वमसि श्वेतकेतो इति इत्यत्र अकार अवग्रहेण पदच्छेदः कर्तुं शक्यते इति। अपि तु एवं कृते वाक्यास्वारस्यं कथं वाक्यास्वारस्यं? स आत्मा तत्त्वमसि इति वर्तते। स आत्मा तत्त्वमसि इत्यत्र अतत् त्वमसि इति पदच्छेदं कृत्वा मुख्यार्थविधयैव त्वं परमात्मस्वरूपः नासि इति अर्थः क्रियेत वा? तत् त्वम् असि इति पदच्छेदं कृत्वा लक्षणया परमात्मस्वरूपोऽसि इत्यर्थः क्रियेत वा? कः साधीयानर्थः? अनया रीत्या प्रकरणं भिद्यते। प्रकरणभङ्गः भवति इति तावत् वक्तव्यः। तत्र यः अर्थः उपक्रान्तः, यः अर्थश्च उपसंहृतः, सर्वस्मिन् अखण्डे प्रकरणे यो अर्थः प्रतिपादितः तस्य अर्थस्य विरोधो भवति इति तावत् वक्तव्यं। तन्न भवति। प्रकरणे न क्वापि अभेदः उपदिश्यते। सर्वस्मिन् प्रकरणे तदुपरिष्टात् ग्रन्थकारेणाप्युच्यते नवदृष्टान्तपूर्वकं नवधा तत्त्व स आत्मा तत्त्वमसि श्वेतकेतो स आत्मा तत्त्वमसि श्वेतकेतो इति नवकृत्वः श्रूयते। छान्दोग्ये उपनिषदि नवसु
वाक्येषु उपसंहारे इदं वाक्यं पठ्यते। तत्र नवधा दृष्टान्ताः प्रदर्शिताः, नवभिर्दृष्टान्तैः विषयम् उपपाद्य उपसंहारः क्रियते, स आत्मा तत्त्वमसि। तत्र सन्दिह्यते इदानीं स आत्मा तत् त्वमसि इत्युच्यते वा, उपसंहारः अतत् त्वमसि इत्युच्यते वा इति सन्देहे सति उभयथापि पदच्छेदसम्भवे व्याकरणज्ञस्य सन्देहः जायते। कथमत्र पदच्छेदः? अतदिति स्याद्वा तदिति स्याद्वा इति कथं निर्णीयते? तत्र प्रकरणं दृश्यते, प्रकरणे यो अर्थः अपेक्षितः तथा पदच्छेदः क्रियते। समग्रस्य प्रकरणस्य यो अर्थः अविरोधी स्यात् तथा पदच्छेदः क्रियते। यथा शब्दो नित्यः इति वाक्यं वर्तते। शब्दः नित्यः इत्यपि पदच्छेदः भवति, शब्दः अनित्यः इत्यपि पदच्छेदो भवति। कथं क्रियेत? शब्दो नित्यः घटवत् इति दृष्टान्तः इति दीयते, तर्हि घटः दृष्टान्तत्वेन अनेन दत्तः, तस्मात् अनित्यः इति छेदः कर्तव्यः इति निर्णयः कर्तुं शक्यते। तस्मात् प्रकरणवशात् पदच्छेदनिर्णयः करणीयः। किमत्र प्रकरणं? दृष्टान्ताः नव तावत् प्रदर्शिताः मूले। शकुनिसूत्रदृष्टान्तः एकः आदौ तावत्। यथा शकुनिः सूत्रेण प्रबद्धो दिशं दिशं पतित्वा अन्यत्रायतनमलब्ध्वा सूत्रमेव उपाश्रयते एवमेव सौम्य मनो अन्यत्रायतनमलब्ध्वा दिशं दिशं पतित्वा प्राणमेवोपाश्रयते प्राणबन्धनं हि सौम्य मनः इति उपनिषदि श्रूयते। सत्यम्। अयमेको इत्युक्त्वा तदनन्तरं प्राणबन्धनं सौम्य मनः इत्युक्त्वा तदनन्तरं सन्मूलाः सौम्येमा, तस्यैव सत्शब्दवाच्यत्वम् उक्त्वा सन्मूलाः सौम्येमाः प्रजाः सदायतनाः सत्प्रतिष्ठाः इत्युक्त्वा तस्यैव स एषो अणिमा स एषो अणिमा एतदात्म्यमिदं सत्यं इदं सत्यं तत्सर्वं स आत्मा तत्त्वमसि श्वेतकेतो इत्युपसंह्रियते। आदौ दृष्टान्तात्मम् अभिधाय तस्य विवरणं कृत्वा उपसंह्रियते। प्रथमस्तावत् दृष्टान्तः शकुनिसूत्रयोः दृष्टान्तः दीयते। यथा शकुनिः सूत्रेण प्रबद्धः दिशं दिशं पतित्वा अन्यत्र आयतनम् अलब्ध्वा, स्वयं बद्ध इति शकुनिर्न जानाति, तस्मात् अहं पतेयम् इत्याशया तस्यां दिशि पतति एतस्यां दिशि पतति, यत्र क्वापि पतेत् अन्ततः तत्र सूत्रेण प्रबद्धत्वात् उपरि गन्तुं न प्रभवति। पतित्वा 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 अन्ते विश्रान्तः यत्र स बद्धः तं पञ्जरमेव आगत्य अन्ते उपविशति। पञ्जरम् इति केज् इति चिन्त्यते। यस्मिन् यस्यां स्थूणायां बद्धः तन्निकटे आगत्य उपविशति। एवं मनः प्राणबन्धनं हि सौम्य मनः। मनः इति जीव उच्यते, प्राण इति परमात्मा। तथा प्राणाख्ये भगवती जीवः बद्धः, यथा सूत्रेण शकुनिः बद्धः एवं जीवः परमात्मना बद्धः, अन्ते तमेव उपाश्रयते। प्राणबन्धनं सौम्य मनः, सन्मूलाः सौम्येमाः प्रजाः सदायतनाः सत्प्रतिष्ठाः। ततः आगताः तत्प्रतिष्ठाः अन्ते तमेव प्रतिनिवर्तन्ते इत्युक्त्वा तस्मात् उपसंहारः क्रियते श्वेतकेतुं प्रति। स अणिमा ऐतदात्म्यं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति। तर्हि यथा शकुनिः सूत्रेण बद्धः तथा त्वं जीवः परमात्मना बद्धः इति दृष्टान्तम् अभिधाय यदि उपसंहारः क्रियते, तर्हि तत्त्वमसि इत्युक्ते त्वं परमात्मासि किं तर्हि सूत्रं शकुनिरेव अस्ति इति दृष्टान्तत्वेन अभिहितम्। आहो शकुनिसूत्रयोः भेदस्तत्र विवक्षितः। भेद एव दृष्टान्ताभिधानात् उपसंहारोऽपि भेदपरतया कर्तव्यः। तस्मात् अतत् त्वम् असि इति पदच्छेदः अत्र श्रुतेर्विवक्षितः इति प्रकरणवशात् ज्ञायते। तत्तु महाप्रकरणे स्यात्। षष्ठे छन्दोग्ये इदं न श्रूयते, अन्यत्र छन्दोग्ये क्वापि। षष्ठे प्रकरणे श्रूयते। षष्ठे अध्याये छन्दोग्ये षष्ठे अध्याये वा श्रूयते वा? अस्तु। यस्याम् अनुपूर्व्यां तत्त्वमसि श्रूयते, ऐतदात्म्यं तत्र यत् महावाक्यं तत्र तत्त्वमसि इति गृह्णाति, तत्र यदि अतत्त्वमसि इति अतः विवक्ष्यते,
उपक्रान्तः यः अर्थः तस्य फलं न लभ्यते कुतः तादात्म्यबोधकं वाक्यम् उपक्रमे यद्यस्ति तर्हि उपसंहारे तादात्म्यं न चेत् बोध्यते उपक्रान्तस्य फलं न लभ्यते इति वक्तव्यम् उपक्रमे तादात्म्यबोधकं वाक्यमेव न क्वापि नास्ति इदं प्राथम्येन तादात्म्यबोधकं वाक्यम् इदमेव छान्दोग्ये श्रूयते ततः पूर्वं नैकमपि पदं तादात्म्यबोधकं प्रस्तुतम् छान्दोग्ये न दृश्यते आनीयतां छान्दोग्यम् अहं दर्शयिष्यामि छान्दोग्ये नैकमपि पदं तादात्म्यबोधकं प्रस्तुतम् इदमेव प्रथमतः श्रूयते यत् प्रस्तुतं भवतः पूर्वं पुनः आदौ तावत् एवं वर्तते श्वेतकेतुः अनूचानमानी स्तब्ध एयाय इति सय एषो अणिमा एतदात्म्यम् इदं सर्वं तत्सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति सर्वत्र वाक्यभावात् तादात्म्यं बोध्यते ऐतदात्म्यम् इत्युच्यते सय एषो अणिमा सा एषो अणिमा तत्र तादात्म्यं पुनः ऐतदात्म्यमिदं सर्वं तत्र तादात्म्यं तत्सत्यं तत्रापि स आत्मा तत्त्वमसि निषेधः क्रियते भवतु न क्वापि निषेधः क्रियते यदुच्यते यदुद्दिश्य इदं विशिष्टं सर्वेषां वाक्यानां तत्र एतावत् सत्यं यत् तत्र तस्मिन् महावाक्ये पूर्वत्र नैकत्रापि उपवाक्ये निषेधः कृत इति एतावत् सत्यं परन्तु पूर्वस्मिन् वाक्ये ऐक्यं वा तादात्म्यं वा बोधितमिति नैव वक्तुं शक्यते ऐतदात्म्यम् इत्यस्य एतदात्मसम्बन्धी इत्यर्थः इत्युक्तं किल तस्मात् तस्य ऐक्यम् अर्थः तादात्म्यम् अर्थः इति नैतावत्पर्यन्तं सिद्धं तत् साधनीयं सय एषो अणिमा इति तु केवलं पूर्वत्र अणिमत्वेन अणुतरत्वेन प्रसिद्धस्य भगवतः परामर्शे एव क्रियते तत्र न किञ्चित् भेदो वा अभेदो वा बोध्यते अयं तादृशः विशिष्टः सत्यं सय एषः अणिमा पूर्वत्र यः अणिमशब्देन प्रस्तुतः सः इति तावदेव उच्यते ततः परम् ऐतदात्म्यम् इदम् इति तत् भगवत्सम्बन्धित्वम् उच्यते सः आत्मा इति तस्य आत्मशब्दवाच्यत्वं निर्धार्यते तत्र भेदस्य अभेदस्य वा प्रतिपादनप्रसङ्गे एव नास्ति अयं गौः इत्युच्यते यथा निर्धारणार्थं यदि कश्चन अयं गौर्वा न वेति सन्दिह्यते चेत् तत्र अयं गौः इत्यनेन निर्धार्यते एवं जगत् नियन्तुः यत् सम्बन्धी इदं जगत् तस्य आत्मत्वं निर्धार्यते अयमात्मा इति सः आत्मा तत् त्वं नात्मा इति तन्निषेधः क्रियते तत्रैव आत्मशब्दवाच्यत्वं निर्धार्य त्वं तु तादृशः न इति तन्निषेधः क्रियते इति आदौ निर्धारणीयान् अंशान् उक्त्वा वाक्ये उपसंहारे यन्निषेधनीयं यन्निषेध्यं तन्निषिध्यते निर्धारणीयान् अंशान् निर्धार्य अन्ते नैव अयमपि अर्थः वक्तुं शक्यते इति केवलम् अतत् त्वमसि इत्येव पदच्छेदः इति न ग्रन्थकर्तुराशयः नापि द्वैतीनाम् आशयः परन्तु यदि लक्षणा आश्रियते किमिति अतदिति पदच्छेदं कृत्वा वाच्यार्थे एव नाश्रियते इति एवं पृच्छ्यते स एवम् उपक्रमोपसंहार आनुकूल्यमपि भवति वाच्यार्थः अबाधित एव स्वीकृतोऽपि भवति दृष्टान्तोऽपि तत्र केवलं शकुनिसूत्रदृष्टान्तः दीयते ततः परं यथा मधुकृतो नितिष्ठन्ति नानात्ययानां वृक्षाणां रसानां समवहारमेकतां गमयन्ति ते यथा तत्र न विवेकं लभन्ते अमुष्याहं वृक्षस्य रसोऽस्मीत्यमुष्याहं वृक्षस्य रसोऽस्मीति एवमेव खलु सौम्येमाः प्रजाः सति सम्पद्य न विदुः सति सम्पत्स्यामः इति अन्यः दृष्टान्तः इत्युक्त्वा एव स एषोऽणिमा ऐतदात्म्यमिदं सर्वं तत् सत्यं स आत्मा तत्त्वमसि श्वेतकेतो इति भूय एव मा भगवान् ज्ञापयत्विति स तथेति होवाच एवं भवति एकः दृष्टान्तः दीयते ततः परम् इदम् उपसंह्रियते पुनः पुत्रः पितरं पृच्छति भूय एव मा भगवान् विज्ञापयतु नावगतं सम्यक् नावगतम् अन्यः दृष्टान्तः उदाह्रियतां तेन दृष्टान्तेन पुनः विषयः प्रतिपादितामिति स तथेति होवाच पिता पुनरन्यं दृष्टान्तं दत्त्वा तेन दृष्टान्तेन प्रमेयं प्रतिपाद्य एवं नवदृष्टान्ताः दत्ताः सर्वत्र भेदे एव दृष्टान्तः दत्तः नैकत्वाप्यभेदे मधु यथा मधुकरैः भिन्न पुष्पैः मधु संगृह्यन्ते ततः परं मधु एकत्र मधु निष्पाद्यते
तथा भिन्नभिन्नपुष्परसानाम् एकत्र समोहारे अस्य पुष्पस्य अहं रसः अस्य पुष्पस्य अहं रसः इति तत्र मिलितानां मधुरसानां यथा भेदज्ञानं न भवति एवं सति सम्पद्य न विदुः सति सम्पत्स्यामहे। जीवापि परमात्मानं प्रविश्य आत्मनः भेदं न विदुः इत्येव तत्र उच्यते, भेदः नास्ति इति नोच्यते। पुष्परसानाम् एवं यथा नद्यः समुद्रायणाः समुद्रं प्राप्य अस्तं गच्छन्ति स समुद्रे एव भवति। एकस्मिन् उदाहरणे संशयः लवणमेतदुदके वधाय मा प्रातरुपसीदथा इत्युच्यते। अयमेको दृष्टान्तः। तत्र तद्ध तथा चकार। तत्र लवणस्य तिरोभावः स्पष्टमुच्यते। लवणस्य तिरोभावः स्पष्टं दृश्यते। तेन किं प्रतिपाद्यते? यथा जले तत्र अन्तादाचामेति कथमिति लवणमिति, मध्यादाचामेति कथमिति लवणमिति, अन्त्यादाचामेति कथमिति लवणमिति, अभिप्रास्येन तथमोपसीदथा इति एवमुच्यते गुरुणा। तत्र सर्वत्रापि जले अन्तर्बहिश्च लवणं व्याप्तं वर्तते, तदपि न दृश्यते। यथा तथा जगदन्तर्बहिश्च सर्वं व्याप्य भगवान् वर्तते चेदपि न अस्माभिः न दृश्यते, शक्त्या अनुमीयते। यथा लावण्येन जले लवणम् अन्तर्गूढं वर्तते इति, लावण्येन क्षारतया जलस्य यथा लवणम् अत्र वर्तते इत्यनुमीयते एव, केवलं न प्रत्यक्षतः दृश्यते। एवं शक्त्या अचिन्त्यशक्त्या एतादृश जगन्निर्माणार्थं कश्चन भगवान् अपेक्षितः इत्यनुमीयते, केवलं न प्रत्यक्षेण दृश्यते इति। भेदार्थमेव किल अयमपि दृष्टान्तः दत्तः, तत्र नाभेदप्रसङ्गः इति। सर्वत्रापि भेद एव दृष्टान्तः दत्तः। तस्मात् उपसंहारः कथं तत्त्वमसि इत्युच्यते? अभेदप्रसङ्गः न क्वापि दृश्यते नैकस्मिन्नपि दृष्टान्ते नैकस्मिन्नपि दृष्टान्ते इति उच्यते चेत् अतत्त्वमसि अवश्यम् अङ्गीकार्यम् एतेषाम् अन्येषां व्याख्यानानां कागदे लक्षणविषये यत् प्रस्तुतं सर्वं त्यक्त्वा अतत्त्वमसि इति सिद्धान्तं महता कण्ठेन वक्तुं शक्यते न? शक्यते। तदेव तन्न क्रियते। न कैः न क्रियते? अद्वैतिभिः द्वैतिभिः तथैव अतत्त्वमसि इत्यपि तत्त्वनिर्णये आगमिष्यति। तत्त्वनिर्णये स्वयं मध्वाचार्या एव आहुः अतत्त्वमसि सात्मा तत्त्वमसि इत्यत्र असत्त्वमसि इत्येव पदच्छेदः मया क्रियते। यतः नवकृत्वः सदृष्टान्तं भेदस्यैव उपदेशात् इति तत्त्वनिर्णये मध्वाचार्यैरेव उक्तम्। अस्मिन् पुस्तके तु अन्यानि व्याख्यानान्यप्युक्तानि। यतः अतत्त्वमसि इत्येव पदच्छेदः इति न नियमः। अतत्त्वमसि इत्यपि पदच्छेदः क्रियते, तत्त्वमसि इति पदच्छेदेपि। यतः एवं व्यवस्था वर्तते वेदेषु। पुरा तु एवं नियमः आसीत्, यथा संहितापाठः तथा पदपाठः इति वेदेषु व्यवस्था कृता। पदपाठः नियतः इति हेतोः पुरा एवमेव पदपाठः आसीत्, यत् सः आत्मा तत् त्वम् असि इति पदपाठं पेठुः। तर्हि तस्य पदपाठस्य का गतिः? अतत्त्वमसि इति भवद्भिः व्याख्यानं क्रियते चेत् तत् त्वम् असि इति पदपाठस्य का गतिः? यथा संहितापाठः वेदे नियतः तथा पदपाठो नियतः। वल्लभाचार्यैः अयमेव दोषः मध्वाचार्योपरि अभिहितः। ये तु अतत्त्वमसि इति पदच्छेदं कृत्वा व्याचक्षते तत् पदपाठविरुद्धमिति अस्माभिर्नाद्रियते इत्युक्तम् वल्लभाचार्यैः। न कोऽपि अन्यो दोषः अस्मिन् अर्थे निर्दिष्टः तेन। पदपाठविरुद्धः इति नास्माभिराद्रियते इत्युक्तं। परन्तु मध्वाचार्यस्य अयमाशयः, वेदे यः पदपाठः उक्तः सः पदपाठः अङ्गीक्रियते, न दोषः, परन्तु स एव पदपाठः इति नियमो नास्ति। पदपाठान्तरमपि क्रियेत। पदपाठः तत्र उक्तः स्वीक्रियते, नहि वेदान्तरं भवति। इदानीं तत्र दृष्टान्तः कथ्यते मया। पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम् इति पुरुषसूक्ते वर्तते। तत्र पुरुषः एव इदं सर्वं
इति पदच्छेदः पदपाठे उक्तः। पुरुषे एव इति व्याख्यातृभिः सप्तम्यन्ततया अपि पदच्छेदः क्रियते। एवं ईशावास्यम् इदं सर्वं यत्किञ्च जगत्यां जगत् इति वर्तते। अत्र ईशावास्यम् ईशावास्यम् इति क्वचित् पदपाठः क्रियते। ईशावास्यम् इति द्वे पदे इति, अन्यस्यां श्रुतौ ईशावास्यम् एकम् इत्येकं पदमिति। ईशस्य आवास्यम् ईश आवास्यम् इति। ईशावास्यमिति एकः पदपाठः, अपरस्यां श्रुतौ तस्या एव श्रुतेः मन्त्रस्य ईशावास्यमिति पदपाठः। एवं पदपाठवैविध्यं शास्त्रकृत् सम्मतम्। यदि मूलानुपूर्वी न भज्यते, केवलं पदान्येव भिन्नतया विभज्यन्ते, तर्हि पदपाठान्तरं, तर्हि पदपाठपठनस्य किं प्रयोजनम् इति प्रष्टव्यं स्यात्। पदपाठव्यवस्था तर्हि किमर्थं कृता? यदि अन्येपि पदपाठाः पठनीया भवेयुः, किमर्थं पदपाठः कृतः पठितः इति अयोगव्यवच्छेदार्थम् इत्युच्यते मया। अयोगव्यवच्छेदाय पदपाठः न अन्ययोगव्यवच्छेदाय इति। पठनस्य द्वयं फलं भवति, अयोगव्यवच्छेदः अन्ययोगव्यवच्छेदः इति। अयोगव्यवच्छेदो इदानीं रामः पटुरेव इत्युच्यते। रामः पटुरेव, अत्र एवकारेण किमुच्यते? अयोगव्यवच्छेदः उच्यते। रामः इति कश्चन पुरुषः वर्तते इत्यर्थः। रामः पटुरेव इति मया उच्यते। तदानीं किं बोध्यते? रामे पटुत्वं युज्यत एव इति। पटुरेव इति रामे पटुत्वं युज्यत एव, परन्तु रामात् इतरत्र पटुत्वं न निराक्रियते तत्र एवकारेण। अयम् अयोगव्यवच्छेदः इत्युच्यते, न तु अन्ययोगव्यवच्छेदः। अन्येषुपि पटुत्वं वर्तते, रामोऽपि पटुरेव इत्युच्यते। अस्मिन् ग्रामे अयमेव श्रीमधनिकः इत्युक्ते अन्ययोगव्यवच्छेदः। अस्मिन् ग्रामे अयमेव धनी, अन्येषां एतावत् धनं नास्ति इति। अन्येषु धनयोगं व्यवच्छिनत्ति अयम् एवकारः। राम एव पटुः इत्युक्ते अन्यः कोऽपि पटुर्नास्ति इति बुध्यते। एव अवधारणस्य द्वे प्रयोजने भवतः, अयोगव्यवच्छेदो वा अन्ययोगव्यवच्छेदो वा। एवं पदपाठेन अयोग एव व्यवच्छिद्यते, एवमपि पदपाठः युज्यते इति। तादृशपदपाठस्य अयुक्तता न अङ्गीक्रियते, परन्तु अन्यस्यापि योगः वर्तते एव, पदपाठान्तरस्यापि योगः सम्भवत्येव इति। अन्ययोगस्य व्यवच्छेदः पदपाठेन न भवति, केवलम् अयोगः व्यवच्छिद्यते इति। अयोगव्यवच्छेदाय पदपाठः नान्ययोगव्यवच्छेदाय इति व्यवस्था कर्तुं शक्यते। पदपाठस्य पौरुषेयत्वम् अङ्गीक्रियते। पदपाठः पौरुषेय एव, पदपाठस्य पौरुषेयत्वम् इदानीं ऋक्शाखायां ऋग्वेदे यः पदपाठः दृश्यते स तु शाकलेन कृतः इत्येव प्रथा। शाकलसंहिता इति इदानीम् उपलभ्यमानस्य ऋग्वेदभागस्य शाकलसंहिता इत्येव नाम, यतः तां संहितां विभज्य तत्र पदपाठव्यवस्थां शाकलाख्यः मुनिः चकार इति हेतोः। एवं स्थिति अतत्त्वमसि इति संभाविते उपनिषद् महावाक्ये कः अर्थः भवतः? दृष्टान्तनवकपूर्वकं भेदस्य प्रतिपादितत्वात् भवान् भगवान् न भवति इति। तस्य अवकाशः कः इति इदानीं किं व्यवसानं यदि चेत् निषेधस्य को अवसरः इति तावत् प्रष्टव्यः भवति। यदि जीवस्य भगवत्वं प्रसक्तं स्यात् तन्निषेद्धव्यं भवेत्। किमर्थं भगवत्स्वरूपत्वं निषिध्यते तत्तावत् वक्तव्यं भवति। तेषां तत्त्वमसि इति अवकाशः वर्तते, यतः अहं न परमात्मा इति भ्रान्तिर्वर्तते जीवस्य, तदर्थं त्वं परमात्मैवासि इति उक्तिः सङ्गच्छते। परन्तु द्वैतिनां मते त्वं परमात्मा न भवसि इति किमर्थम् उच्यते? न हि कोऽप्यहं परमात्मा इति बभ्राम इत्ययं प्रश्नः वर्तते। तदर्थम् एवम् उच्यते। तदेव तत्र उपक्रमे श्वेतकेतुः अध्ययनं गुरुकुलात् अधीत्य सर्वाणि शास्त्राणि अधीत्य आगतवान्। तदा तस्य स्थितिः कीदृशी आसीत् इति चित्रणं दीयते। अनूचानमानी स्तब्धः एयाय इति।
अहं सर्वज्ञः मत्तः अधिकं सर्वज्ञः को वर्तते जगति इति अनूचानवाणी स्तब्धः पितरम् उपेत्य किं पिता मया अभिवन्दनीयः अथवा नेति विचारयन्नासीत् तावत् स्तब्धता तस्य आसीत्। तदानीं तस्य स्तब्धता निरासार्थं किं भवान् भ्रमति अहं सर्वज्ञः अहं सर्ववित् मत्तः अधिकः ज्ञाता नास्ति इति येन विज्ञातेन सर्वमिदं ज्ञातं भवति किं त्वया तज्ज्ञातम् इति पिता पृच्छति। तदानीम् अयम् अपूर्वः प्रश्नः न मया अवगतपूर्वः इति स वदति। तस्मात् स्तब्धो मा भूः सर्वस्याप्यधिकः श्रेष्ठः भगवान् कश्चन वर्तते तत्पुरतः त्वं कीदृशोऽपि न सर्वेऽपि जीवाः तस्मात् भिन्नाः अल्पाश्च तत्सेवया तत्शरणागत्या भवतः मोक्षणं स्यादस्मात् बन्धादिति उपदेशेन स्तब्धतां पुत्रस्य निवारयामास पिता इत्येवं विवरणम् उपक्रमात् दीयते। उदालकेन कश्चन गूढाशयः प्रस्तूयते तां विद्यां जानासि वा इति पृच्छसि। सत्यं नेति न जानामि इति श्वेतकेतुः प्रतिददाति। अस्याः विद्यायाः प्रसक्तौ तत्त्वमसि इति अतत्त्वमसि इति निषेधवाक्यं सङ्गच्छति वा? अयं निषेधः अस्या विद्यायाः स्वारस्यं वा? सत्यमेव तत्र तस्य यया विद्यया अनवगतया पूर्वं तस्य स्तब्धता आसीत् यया च अवगतया तस्य स्वज्ञानम् आसीत्। पूर्वं तु अहं भगवान् इति ज्ञानं नोत्पन्नं तादृशं विद्वान् इत्येव। सत्यं स्तब्धता निरासार्थमेव तदुच्यते। एवं तत्र अन्योप्याशयः वर्तते तस्य तथा मनसि अहमेव भगवान् इति भ्रान्तिः अस्तु वा मामाभूत् परन्तु इयं तावत् नास्त्येव इति कथं वक्तुं शक्यते? मा भूत् नास्त्येव इति स्वीक्रियतां तस्य तादृशी भ्रान्तिः नासीदेव परन्तु अहं महान् पण्डितः इत्येव केवलं शिरोभारः आसीत् महान् पण्डितः इति। पिता अवगच्छति स्म तस्य शिरोभारं परन्तु पित्रा अन्यदपि उपदिश्यते। तत्र अहङ्कारस्य किं बीजम् आत्मनश्रैष्ठ्यप्रज्ञा किल अहङ्कारबीजं। मूलतः आत्मनश्रैष्ठ्यप्रज्ञा अन्ततः अहं मत्तः परतरं नान्यदस्ति इति ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी इति गीतायाम् उच्यते। अहङ्कारप्रज्ञायाः इयं काष्ठा यद् अन्ततः मदन्यः कश्चन ईश्वर एव नास्ति इति हैरण्यकशिपवं यथा हिरण्यकशिपुर् मेने तद्वत् तादृशी प्रज्ञा प्रसङ्गवशात् निरस्यति इति वक्तुं शक्यते। यथा स्तब्धतायाः इयं पराकाष्ठा यद् भगवानेव अहम् इति प्रज्ञा। भवान् इदानीम् एतावत् स्तब्धः एवमेव स्तब्धता चेत् वर्धते अन्ते एवमपि प्रज्ञाते स्यात् अहमेव ईश्वरः मत्तः कोऽन्य ईश्वर इति। तस्मात् पुत्रस्य सम्यक् ज्ञानार्थं तादृशी पराकाष्ठा अपि स्तब्धतायाः निरस्यते आशङ्की निरस्यते न तु प्राप्ता इति निरस्यते किन्तु प्राप्येत इत्याशङ्की निरस्यते। यतः सर्वापि मतिः यथा द्वैतबुद्धिः तथा अद्वैतबुद्धिरपि अनादित एव जीवानाम् आसीदेव न हि इयं शङ्कराचार्येण सृष्टा अद्वैतप्रज्ञा। तत्र भवद्भिः लक्षणम् आश्रयते कुत्र प्राप्येत इति भावना नैव अद्वैतबुद्धिः पुरापि आसीत् किल। अद्वैतबुद्धिः इयम् अद्वैतप्रज्ञा न हि शङ्कराचार्यैः इदमुपज्ञं प्रस्तुता पुरा तादृशी बुद्धिः अद्वैतबुद्धिः द्वैतबुद्धिश्च अनादिते एव मनुष्यबुद्धौ आसीदेव द्वयमपि। तस्मात् तादृशी प्रसक्तिः ते मनसि मा भूत् इति पुत्रं शिक्षयन् पिता एवमाह इति सङ्गच्छते। अन्योप्यर्थः उच्यते किल
तत् तस्मात् इति पञ्चम्यर्थः अन्ये अर्थाः उच्यन्ते। अयमप्यर्थः किमर्थं न साध्यते? लक्षणां विना वाच्यार्थत एव इत्यर्थः वेदप्रत्ययः कर्तुं शक्यते, किमिति सोऽर्थः त्यज्यते इत्येकम्। अन्यच्च लक्षणा क्रियते चेदपि गङ्गायां घोषः इति वाक्यं वर्तते। किं पदद्वयमपि लाक्षणिकमित्युच्यते? आहो एकमेव पदं गङ्गायाम् इत्यस्य लक्षणा क्रियते, न हि घोषपदस्यापि। यदि गङ्गायाम् इति पदस्य लक्षणा क्रियते तर्हि घोषपदस्य न लक्षणा क्रियते। यदि घोषपदस्य लक्षणा क्रियते तर्हि न गङ्गायां पदस्य। घोषः इत्यस्य नौः इत्यर्थः लक्षणे आह्रियते चेत् गङ्गायाम् इत्यत्र न लक्षणा। गङ्गाया घोषपदस्य अधीरपल्ली इत्येव अर्थश्चेत् गङ्गापदस्य तीरे लक्षणं। तस्मात् पदद्वये लक्षणा सर्वथा न करणीया। यदि लक्षणा सर्वथा करणीया आश्रयणीया इत्येव आग्रहः तर्हि द्वयोर्पदयोर्मध्ये एकस्य पदस्य लक्षणा आश्रयणीया स्यात् कथञ्चित्। अस्मिन् वाक्ये तु उभयत्र लक्षणा आश्रयते। सत्यं, तत् पदस्यापि यद् विशिष्टांशत्यागेन चैतन्यमात्रे लक्षणा, त्वं पदस्यापि विशिष्टांशत्यागेन चैतन्यमात्रे लक्षणा इति तेषां सिद्धान्तः। तत्त्वं पदयोः उभयोरपि लक्षणा इति। इदानीम् उच्यते एभिर्ग्रन्थकारिः अयि भोः यदि कथञ्चित् यथा तथा च लक्षणैव आश्रयणीया इत्याग्रहः तर्हि एकस्यैव पदस्य लक्षणा आश्रियतां, न द्वयोरपि पदयोः। यदि वेदवाक्यम् एवं रूपं स्यात् अस्य तव च अभेदः अस्ति, तत्र लक्षणा आश्रयणीया वा? सत्यं, तत्रापि लक्षणा आश्रयणीया। तत्त्वमसि लक्षणा आश्रयणीयो भवति। इदं वाक्यं न सम्भवेत् इति मुख्यार्थवृत्त्या न सम्भवेदेव। अस्य तव च, अस्येति इति ब्रह्मणः इति किल, ब्रह्मणः तव च अभेदः अस्ति इति तस्य ब्रह्मणः अस्य, तत्रापि लक्षणा आश्रयणीयो भवति, अन्यथा मुख्यार्थबोधो न भवति, अद्वैतमतरीत्या न भवत्येव। सन्ति वाक्यानि अभेदं बोधयन्ति लक्षणां विना। प्रायः यतः लक्षणां विना तत् स्वरूपमेव न बोध्यते। कथं तत् स्वरूपं केन पदेन प्रतिपाद्यते? इदानीम् अद्वैतानां इयं समस्या, यस्मात् तत् अशब्दम् इत्युच्यते, स्वरूपं केनापि पदेन न उच्यते इति। तस्मात् कथं तत् प्रतिपाद्यते लक्षणां विना? तस्य अवाच्यत्वात् ब्रह्मबोधं प्रति, ब्रह्मणा अभेदबोधं प्रति च लक्षणैव आश्रयणीया, नान्या गतिस्तेषाम्, अन्या विधैव नास्ति इति। यतः ब्रह्मस्वरूपं केनापि पदेन न वच्यते, न प्रतिपाद्यते इति तेषां सिद्धान्तः, तेषां समयः। तस्मात् इदानीम् एभिः उच्यते यदि कुलमेव नष्टं भविष्यति तस्मिन् समये त्यजेत् एकं कुलस्यार्थे इति आभाणकं वर्तते। तस्मात् कुलस्य त्यागप्रसङ्गे कुलं रक्षित्वा एकस्त्याज्यः। तस्मात् समग्रस्य वाक्यस्य त्यागः यदि प्रसज्यते तर्हि वाक्यं रक्षित्वा एकं पदं लक्ष्यताम्, न द्वे अपि पदे। तस्मात् एकस्मिन् पदे लक्षणा आश्रयताम्। किमिति? तच्छब्दस्य लक्षणा क्रियताम्। त्वम् इत्यस्य त्वं श्वेतकेतुपुत्रत्वेन जातः, उद्दालकपुत्रत्वेन जातः श्वेतकेतुः इत्येव अर्थः। पूर्ववर्ती मनुष्यविशेषः इत्येव अर्थः। तत् इत्यस्य तत्सदृशः इत्यर्थः लक्षणः। यथा सिंहो माणवकः इत्यत्र सिंहसदृशो माणवकः इति बोधो जायते, तद्वत् तत् इत्यस्य तत्सदृशः। यथा भगवान् ज्ञानानन्दरूपः तथा त्वमपि ज्ञानानन्दरूपः इति सदृशः इति लक्षणा क्रियताम्। एकस्मिन्नेव पदे लक्षणा आश्रियते चेत् सम्यक् बोधो भवति। किमर्थं द्वयोरपि पदयोः लक्षणा आश्रियते इति एवम्। न सन्ति अभेदबोधकानि वाक्यानि लक्षणां विना द्वैतमते सम्बोधं व्याहर्तुम् उपायः नास्ति इति सिद्धान्तः। अभेदं बोधयितुम् अद्वैतमते कोऽपि उपायो नास्ति, न शक्यते एव। वाच्यतया अद्वैतं बोधयितुं कथं तेषां सिद्धान्तः व्याहन्येत। यदि वाच्यतया अद्वैतं बोध्यते इत्युच्यते चेत् तेषां सिद्धान्तः व्याहन्येत, भज्येत। अतीव प्रभवा युक्तिः
सत्यं तत्र भवतां वाग्प्रभावः नास्त्येव इति सन्धयित्वा एव तेषाम् एवं परस्परं स्वात्मानं ते स्वयमेव सङ्घर्षे पातयामासुः इति भाति। एवं सङ्कटे स्वात्मानं ते स्वयमेव पातयन्ति। वा ब्रह्मणः वाच्यत्वं नास्ति इति वदन्ति, एवं जगतः निर्वचनीयत्वं नास्ति इति वदन्ति, एवं दुर्घटत्वं वदन्ति, एवं लक्षणया ब्रह्मबोधः इति एवं वदन्ति। एवं परस्परं यथा स्वप्रक्रिया दुर्घटा दुरुपपादा च भवेत् तथा तैरेव प्रक्रिया निर्मिता। सर्वं खलु इदं ब्रह्म इत्यत्रापि अन्यत् अभेदप्रतिपादकं तावत् वाक्यचतुष्टयं तैरुच्यते। अयमात्मा ब्रह्म तत्त्वमसि इति, सर्वं खलु इदं ब्रह्म नेहना नास्ति किञ्चन इत्यादि महावाक्यचतुष्टयमिति तदैरुच्यते। सर्वत्रापि एवमेव सर्वं खलु इदं ब्रह्म इत्युच्यते। सर्वं खलु इदं ब्रह्म इति वाक्येपि किं प्रतिपाद्यते? इदं सर्वं ब्रह्म इति प्रतिपाद्यते। तत्तु तेषां मतेन सम्भवति, यतः जगतः ते मिथ्यात्वम् अङ्गीकुर्वन्ति। मिथ्याभूतं जगत् कथं ब्रह्मस्वरूपं स्यात्? तस्मात् इदं सर्वं ब्रह्म इत्युक्ते अयमर्थः ब्रह्मणः अतिरिक्तं यत्किञ्चिदपि नास्ति इत्यर्थः, न तु सर्वं ब्रह्मस्वरूपमिति। तत्र लक्ष्मी वार्षिणीया। एवं सर्वत्रापि तेषाम् इयं दशा वर्तते, यद् उच्यते तन्न प्रतिपादितुं शक्यते। तस्मात् अन्यदेव किञ्चित् वक्तव्यं, तदर्थं लक्षणम् आश्रियते। इतः परम् अथवा एवमर्थः क्रियता इत्युच्यते इति स आत्मा तत्त्वमसि ऐतदात्म्यम् इत्यत्र आत्मशब्दस्य को अर्थः? आत्मशब्दस्य तावत् एवम् अर्थो भवति, आततत्वाच्च मातृत्वात् आत्मा इति निरुक्तिः क्रियते। यच्च आप्नोति यदादत्ते यच्च अत्ति विषयानिह यच्च अस्य सन्ततो भावः तस्मात् आत्मेति भण्यते इति आत्मशब्दस्य निर्वचनं कृतं पुराणेषु शास्त्रेषु च। यच्च आप्नोति, आप्नोति इति व्याप्नोति इत्यर्थः। व्याप्तिः नैव नैव व्याप्तिः, आपल्व्याप्तौ सर्वदेशस्थितिः। यच्च आप्नोति, यत् आदत्ते, आदत्ते स्वीकरोति, गुणान् शुभं फलं स्वीकरोति इति। यच्च अत्ति विषयान्निह, देहान्तस्थित्वा यः विषयभोगं करोति तत् अदनम्। अत्ति इति आत्मा, आदत्ते इति आत्मा, आप्नोति इत्यात्मा। तथा यच्च अस्य सन्ततो भावः, अत सातत्यगमने इति अत धातुर्वर्तते। सन्ततो भावः नाम त्रिषु कालेष्वपि स्थितिः, नित्यत्वं, सर्वदेशस्थितिः, सर्वकालस्थितिः, तथा आदानं देहान्तस्थित्वा विषयभोगश्च इत्येते आत्मशब्दार्थाः इति। आपल् धातोः आप्नोति इत्यात्मा, दान दाने इति धातोः आदत्ते इति आत्मा, अदभक्षणे इति धातोः अत्ति इत्यात्मा, अत सातत्यगमने इति धातोः अतति इत्यात्मा। एवं चतुर्भिर्धातुभिः अयम् आत्मशब्दः निष्पन्नः इति प्राचीनैः निरुक्तिः क्रियते। तस्मात् यः अन्तःस्थित्वा आदत्ते विषयांश्च भुङ्क्ते, यः व्याप्नोति, यश्च सन्ततः भवति, सः आत्मा इत्युच्यते। आत्मा इति अर्थात् अन्तर्यामी, यः स्वामी अन्तर्यामी आत्मशब्देन उच्यते। बृहदारण्यके पठ्यते यः आत्मानमन्तरो यमयत्येष स आत्मान्तर्याम्यमृतः इति। यः आत्मानम् अन्तरो यमयति एष स आत्मा अन्तर्याम्यमृतः इति। तस्मात् आत्मशब्दस्य वेदेषु अन्तर्यामी इत्यर्थः पठ्यते। सः आत्मा, सः यः जगत् सर्वव्यापी जगत्स्रष्टा, सः आत्मा अन्तर्यामी, तवाप्यन्तर्यामी। त्वं तु तत् ऐतदात्म्यं तदन्तर्यामिकः, सः अन्तर्यामी यस्य तादृशः त्वमसि इत्येवम्। एवं बहुधा भेदपरतया अर्थः कर्तुं शक्यते लक्षणान् विना। अथ च लक्षणा अपेक्षिता एकस्मिन् पदे लक्षणा क्रियेत। एवं यया कयाचित् विधया विचारितेपि भेदपरतयैव अस्याः श्रुतेः अर्थसौकर्यं प्रतिभासते, न कथञ्चिदपि अभेदपरतया अर्थप्रतिपादने। तस्मात् अर्थः लक्षणाश्रयणं किमर्थं क्रियते इति लक्षणाश्रयणस्य उपपत्तिरेव न भासते अस्माकं। तस्मात् लक्षणाश्रयणम् असङ्गतम्, उपक्रम उपसंहारसौकर्यार्थम् इति वक्तव्यं। प्रकरणसौष्ठवार्थं तत्र तत्त्वमसि इत्यस्य लक्षणाश्रयणम् इति आदौ भवता उक्तं। तदपि निराक्रियते उपक्रमे तावदेवं। षष्ठाध्यायस्य उपक्रमे एवं वर्तते, ब्रह्मणः
यः आदेशः यस्य यस्मिन् ज्ञाते सर्वं विज्ञातं भवति सः आदेशः उच्यताम् इति श्वेतकेतुना पृष्टं। स आदेशो भवति इति एष आदेशो भवति इति तस्य विवरणं दीयते। तस्मात् न हि जीवब्रह्मणोः ऐक्यम् उपक्रमे प्रस्तुतं, किन्तु येन ज्ञातेन सर्वस्यापि ज्ञानं स्यात् तस्य प्रधानस्य ज्ञानं सर्वप्रधानस्य ज्ञानं प्रस्तुतम्। उपक्रमे तावदेवं वर्तते। उपसंहारे नवधा दृष्टान्तपूर्वकं स आत्मा तत्त्वमसि श्वेतकेतो इति उपसंह्रियते। एवं तत्र अतत्त्वमसि इति वा तत्त्वमसि इति वा सन्दिह्येत, परन्तु उपक्रमात् अन्यैश्च हेतुभिः तत्त्वमसि इति वा अतत्त्वमसि इति वा भेदप्रत्ययार्थः करणीयः अभेदप्रत्ययार्थः करणीयः इति निर्णयः कर्तुं शक्यते। उपक्रमः उपसंहारश्च आसीत्। इतः परम् अभ्यासः। अभ्यासो नाम अनुवृत्तिः आवृत्तिः। नवधा आवृत्तिर्वर्तते। नवधापि नवसु दृष्टान्तेष्वपि भेदप्रत्यये एव दृष्टान्तप्रतिपादनं दृश्यते। तस्मात् अभ्यासोऽपि भेद एव वर्तते, उपक्रमोऽपि भेदानुकूलः वर्तते, उपसंहारोऽपि भेदानुकूलः वर्तते। एवम् अपूर्वता फलम् अपूर्वत्वम् अर्थः जीवेश्वर अभेदश्चेत् प्रतिपाद्यते अपूर्वो अर्थः प्रतिपादितो भवति इति। अयि भोः जीवेश्वरभेदोऽप्यपूर्वः न केनापि प्रत्यक्षेण अनुमानेन वा अवगतपूर्वः न हि ईश्वरम् अनवबुद्ध्या ईश्वरभेदः बोद्धुं शक्यते। ईश्वरः यस्माद् वेदेनैव ज्ञायते ईश्वरभेदोऽपि वेदेनैव ज्ञायते इति भेदोऽपि अपूर्व एव। तस्माद् अपूर्वतापि वर्तते, न हि अपूर्वताभङ्गो भवति। ततः परं फलं तस्य तावदेव चिरं अथ सम्पत्स्यते। यावत् पर्यन्तं ब्रह्मणः ज्ञानं जीवस्य न जायते तावदेव चिरं, तावानेव विलम्बः। यदा स ब्रह्मज्ञानी सम्पद्यते अथ विमोक्ष्ये अथ सम्पत्स्यते, सः ब्रह्मणि सम्पन्नो भवति इति तस्य फलम् उच्यते। ब्रह्मज्ञानस्य फलं प्रशंसा क्रियते। तथा अर्थवादः क्रियते, प्रशंसा क्रियते। येनाश्रुतं श्रुतं भवत्यमतं मतम् अविज्ञातं विज्ञातम्। अश्रुतं श्रुतं भवति, अमतं मतं भवति, अविज्ञातं विज्ञातं भवति इति प्रशंसा क्रियते। इति उपक्रमादि षड्लिङ्गानि तथा उपपादन युक्तिश्च उपपत्तिश्च युक्तिश्च उक्ता यथा नवभिः दृष्टान्तैः भेदस्यैव प्रतिपादनात् दृष्टान्तदार्ष्टान्तिकयोः एकार्थत्वस्य अवश्यं भावात् दार्ष्टान्तिकत्वेन अभिमतयोः जीवब्रह्मणोरपि भेदे एव अवश्यम् अत्र उपपादनीयः इति। सर्वत्रापि भेदपरतया प्रतिपादनमेव सङ्गतमिति भाति इति हेतोः अभेदपरतया प्रतिपादनं यदद्वैतिभिः कृतं तदसङ्गतं। न केवलं एतावत् सामसंहिता इति या कृतिः वेदार्थं प्रतिपादयन्ती वर्तते, तस्यां सामसंहितायाम् अस्याः श्रुतेः भेदपरतया प्रतिपादनं विहितम् इति पूर्वैः वेदसम्प्रदायविधिभिः ऋषिभिः अस्याः श्रुतेः भेदपरतया व्याख्यापि कृता उपलभ्यते इति हेतोः सैव आदरणीया न अर्वाक्तनैः शाङ्करैः कृता व्याख्या इति। अत्र सन्दिह्यते सिद्धान्तं ईदृशम् अभेदबोधकवाक्यं न सम्भवति यदि मनसि तद्बोधितुम् इच्छा जायेत कथं कुर्यां, किं कुर्याम्? एतावत्पर्यन्तं तैः या प्रक्रिया अनुसृता सैव अनुसर्तव्या। एवमेव उच्यते भगवान् त्वं ब्रह्मस्वरूपः इति इत्येवमेव प्रयुज्यते। अन्या रीतिः वर्तते, शब्देन बोधयितुम् इयमेव सरणिः आद्रियते। यां रीतिम् आश्रियन्ते सा रीतिः बोधका इति नैव त्वं ब्रह्मस्वरूपः नैव, तथा नैव। त्वं ब्रह्मस्वरूपः इत्युक्ते गुरुणा शिष्यः एवं बोध्यते, शिष्या त्वं वस्तुतः ब्रह्मरूपो वर्तसे, अन्ततः त्वं ब्रह्मैव भविष्यसि। इदानीं संसारदशायाम् अज्ञानात् नाहं ब्रह्मेति ते भ्रान्तिर्वर्तते, त्वं ब्रह्मैव भवसि इति गुरुणा उक्ते लक्षणया वा कया वृत्त्या वा भवतु, परन्तु जीवस्य ब्रह्मस्वरूपता बोधो भवति। अयं बोधः
उपनिषद्वाक्येषु न साधयितुं शक्यते। उपनिषद्वाक्येषु यानि वाक्यानि इदानीं सम्प्रति दृश्यन्ते तेषु तादृशः बोधः नास्ति। एतावदेव उच्यते। गुरुणा उच्येत तत्त्वमसि इति श्रूयते। ब्रह्मस्वरूपो अस्ति सत्यम् इत्येतयोः तावान् भेदः अस्ति नास्ति। परं तत्त्वमसि इत्यस्य त्वं ब्रह्मस्वरूपोऽसि इत्युक्ते तत्रापि लक्षणैव बोधः। ब्रह्मस्वरूपः इत्यत्र ब्रह्मशब्द विषये लक्षणैव गुरुवचनस्यापि लक्षणैव बोधः नैव अभिधया। गुरुवचनस्यापि स्वरूप इत्यस्य यदि स्वरूप तदेव तादात्म्यबोधकं स्वरूपांशे तादात्म्यं बोधयति। स्वरूपांशे न तु धर्मांशे। तत्र सम्मुग्धं ज्ञानं भवति शिष्यस्य। त्वं ब्रह्मस्वरूपः इत्युक्ते सम्मुग्धं ज्ञानं भवति। सम्मुग्धेन ज्ञानेन स तु साधनाय प्रवर्तते। साधनेन तस्य साक्षात्कारः भवति यादृक्स्वरूपः स इति। वचनेन सर्वं न बोध्यते, अत एव अनुभवेन अनुभूयते इति। एतद् ऐक्यं तादात्म्यं जीवब्रह्मणोः केवलम् अनुभूयते, न वाचा वक्तुं शक्यते इति। न च उपनिषद्भिः उच्यते न चैतद्विद्मः न विजानीमः यथैतदनुशिष्यात्। न चैतद्विद्मः न विजानीमः यथा एतदनुशिष्यात्। एतत् कथं पाठनीयम् इत्यपि न जानीमः। वयम् अनुभवामः, जीवब्रह्मणोः ऐक्यम् अनुभूयते अस्माभिः, परन्तु न जानीमः कथं तस्य पाठः करणीयः, कथं शिष्यः बोधनीयः इति न ज्ञायते इति। एवम् उच्यते तैः। शब्दतः निर्वचनं दुष्करं, सम्मुग्धतया उच्यते। सम्मुग्धतया यदुक्तं सम्मुग्धतया नाम न सम्मोहः, सम्मुग्धता नाम सम्मुग्धतया इत्युक्ते अयमर्थः इन्डेफिनिट् इत्युच्यते किल। तत्र निश्चिततया इदमित्थमिति निश्चितं नोच्यते, किन्तु तत्र विशिष्टस्य वा ऐक्यम् आहो विशेष्यमात्रस्य वा इति स्पष्टं न प्रतिभासते। त्वं ब्रह्मस्वरूपः इत्येतावदेव उच्यते। ततः परं गुरूपदेशे जाते सति सः स्वयं अनुष्ठानेन साधनेन साक्षात्कारं सम्पाद्य साक्षात्कारदशायां जानाति यादृक्स्वरूपोऽहं कीदृशञ्च आवयोः जीवब्रह्मणो ऐक्यम् इति साधनेन अवगच्छति। वाचिनैरपि एवमेव उच्यते। विवेकानन्देन कस्मिंश्चित् भाषणे केचन शिष्याः एवं पप्रच्छुः तं कथम् अद्वैतं भवति इति। तत्र एवं प्रश्नः एव न कर्तव्यः, यतः केवलं न हि सम्भाषणेन केवलं वादप्रतिवादाभ्याम् उक्तिप्रत्युक्तिभ्याम् अयमर्थः निर्णीयते, साधनेन अयं प्रत्येतव्यः इति तेन विवेकानन्देन उक्तम् इति तत् पुस्तके। एवं तेपि तथा वदन्ति। प्रायः वाङ्मात्रेण नेदं पर्यवसीयते। एवं सति अस्य वचोवाक्यस्य फलं नतीव महत्। खण्डनस्य वा? सत्यं तत्सत्यं। खण्डनस्य एतावदेव स्थानं यत् तैः यावत्पर्यन्तं वाग्विलासः प्रवर्तते तावत्पर्यन्तमेव खण्डनस्यापि अवकाशः। ततः परम् अस्माभिरप्युच्यते अन्ततः मध्वाचार्यैः अनुव्याख्याने मध्वाचार्यैरप्युक्तं शास्त्रार्थयुक्तानुभवः प्रमाणं तु उत्तमं मतम् इति। यत्र शास्त्रे यो अर्थः प्रतिपाद्यते तत् प्रमाणं नान्ततः। यावता तत् त्वया अनुभूयते तदेव तव प्रमाणम्। अन्यथा केवलं शास्त्रवाक्यमेव कोटेशन्, मियर् कोटेशन् इति उच्यते किल। केवलं शास्त्र उद्धृतं वाक्यं तदा प्रमाणं भवति यदा त्वया तदुक्तः अर्थः स्वयम् अनुभवेन साक्षात्कृतः। शास्त्रार्थयुक्त अनुभवः प्रमाणं। तस्मात् द्वैते वा अद्वैते वा अन्ततः साक्षात्कार एव अनुभव एव प्रमाणमिति उभाभ्यामपि वादिभ्याम् अभिपेयते। तस्मिन् स्तरे विवादः सम्भवति। तस्मिन् स्तरे विवादः सम्भवति वा न वेति को जानाति। यतः साक्षात्कृतब्रह्माणः प्रष्टव्यः। किं भोः भवता ब्रह्म साक्षात्कृतं अद्वैती सम्पन्नः। तत्र एवं वर्तते। एवं वाददशायां वादस्य निष्ठा वर्तते। ततः परं वादः द्वैतेपि न प्रवर्तते द्वैतेपि न प्रवर्तते। तर्क अप्रतिष्ठानादिति ब्रह्मसूत्रमेव वर्तते। तर्क अप्रतिष्ठान, तर्कस्य प्रतिष्ठैव नास्ति।
यावत् तर्के ते प्रतिष्ठन्ते तावत्पर्यन्तं तर्कः अस्माभिः प्रयुज्यते इति एदेव।